नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः नवदेहली तस्य एतत् संस्कृत भाषा दक्षता पाठ्यक्रमस्य वर्गः। तस्य एषः संस्कृत भाषा दक्षता पाठ्यक्रमस्य वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। व्यवहार प्रदीपः द्वितीयः प्रथमः भागः हलन्त स्त्रीलिंग शब्दानां पाठः। वयं हलन्त स्त्रीलिंग शब्दानां पाठं पठितवन्तः। हलन्त स्त्रीलिंग शब्दानां पाठः पाठस्य अन्ते सुभाषितानि सन्ति। एतानि सुभाषितानि कः वक्तुं शक्नोति? कः प्रयत्नं करोति? सुभाषितानि सन्ति, कः वदति? श्वेता महोदय, भवती वदति वा एतानि सुभाषितानि? आं महोदय वदामि। कृपया। मातृदेवो भव, न मातुर्दैवतं परम्। हितं मनोहारी च दुर्लभं वचः। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। कुपुत्रो जायेत् क्वचिदपि कुमाता न भवति। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। यत्रैतास्तु न पूज्यन्ते सर्वास्तत्राफलाः क्रियाः। सुन्दरं, बहु उत्तमम्। अन्यः कः पठति? शिल्पा महोदय, अपर्णा महोदय, अक्षय महोदय। आं महोदय। स्वागतम्। मातृदेवो भव, न मातुर्दैवतं परम्। हितं मनोहारी च दुर्लभं वचः। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। यत्रैतास्तु न पूज्यन्ते सर्वास्तत्राफलाः क्रियाः। सुन्दरं, बहु उत्तमम्। अन्यः कः प्रयत्नं करोति? दीपावली महोदय। आम्। मातृदेवो भव, न मातृदैवतं परम्। हितं मनोहारी च दुर्लभं वचः। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। यत्र नार्यस्तु पूज्यन्ते
रमन्ते तत्र देवताः यत्रैतास्तु न पूज्यन्ते सर्वास्तत्राफलाः क्रियाः। सुन्दरं, बहु उत्तमम्। सर्वे अपि उत्तमं प्रयत्नं कृतवन्तः। एवं प्रकारेण सर्वे अपि वयम् एतेषां सुभाषितानां पठनस्य अभ्यासं कुर्मः। कम अपि अहम पृच्छामि, आप में से किसी को भी मैं पूछ सकता हूं। उच्चारण समय ह्रस्व वर्ण अस्ति, इ ई दीर्घः अस्ति। एतेषां वर्णानाम् अपि वयं किञ्चित् किञ्चित् अवधानं स्थापयामः। ह्रस्व इ अस्ति तर्हि किञ्चित् कालं वदामः, दीर्घ इ अस्ति तर्हि किञ्चित् अधिककालम्। एवमेव अन्येषां ह्रस्व दीर्घ वर्णानां मध्ये अपि उच्चारण समय अवधानं कुर्मः। सुभाषितानां लयः अपि ह्रस्व दीर्घ वर्णानाम् आधारेण किञ्चित् किञ्चित् परिवर्तितः भवति। अतः एतेषाम् उच्चारण समय वयम् अवधानं कुर्मः तर्हि लयः अपि रक्षितः भवति। समीचीनं, सुन्दरम्। एतेषां सुभाषितानाम् अर्थं गतवर्गे अहम् उक्तवान् अस्मि, सत्यं खलु? पुनरावर्तनस्य आवश्यकता अस्ति वा? न। रेकॉर्डिंग अस्ति, तत् श्रोतुं शक्नुमः, शीघ्रमेव उपलब्धं भवति। चलति खलु? तर्हि अग्रिमं पाठं प्रति वयं चलामः। अत्र अभ्यासः अस्ति। अभ्यासे कस्यापि समस्या अस्ति वा? स्वयं लिखितवन्तः, तत्र अवगमनं नास्ति, अस्पष्टता अस्ति, तथा अस्ति वा किमपि? न। नास्ति। द्वितीयः प्रश्नः अस्ति, प्रातिपदिकं किम् इति। योषितः किं प्रातिपदिकम्? आशिषः किं प्रातिपदिकम्? आशीष। अप्सरसः किं प्रातिपदिकम्? अप्सरस। वाक् किं प्रातिपदिकम्? वाच्। सर्वेषाम् उत्तरं समानमस्ति? अस्तु। अदृष्ट्वा सुभाषितपूर्तिं कुर्वन्तु। अहं गतवर्गे स्वीकृतवान् अस्मि, किन्तु पुनरपि एकवारं स्वीकरोमि, निमेषद्वयस्य कार्यमस्ति। यत्र नार्यस्तु पूज्यन्ते, का वदति? गीता महोदय, वदतु। रमन्ते तत्र देवताः। सुन्दरम्। अक्षतमस्तु पुण्यं, कः वदति? अहं वदामि। आमां, स्वागतम्। अक्षतामस्तु पुण्यं जगति धर्मस्य भवतु जयः। सुन्दरं, समीचीनम्। इतोपि कः वदति? कुपुत्रो। अहं वदामि। कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। सुन्दरम्। इतोपि अग्रे? अहं वदामि। आम्, स्वागतम्। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। सुन्दरं, बहु उत्तमम्। अन्तिमं वचनं कः वदति? आम्। हितं मनोहारी च दुर्लभं वचः। समीचीनं, सुन्दरं, धन्यवादः। स्वागतम्। पश्यन्तु, सुभाषितं लघु लघु अस्ति, किन्तु वदामः तर्हि तत् अवगमनं भवति। अद्य चलामः प्रथमः स्तबकः, षष्ठः पाठः, षष्ठं पाठं प्रति। षष्ठः पाठः, पाठसंख्या पाठ्यबिन्दुः अस्ति हलन्त नपुंसकलिङ्गाः शब्दाः। प्रथमपाठे वयं किं पठितवन्तः? प्रथमपाठे स्त्रीलिङ्गशब्दाः। पञ्चमपाठे हलन्त स्त्रीलिङ्गशब्दाः। चतुर्थे पाठे किं पठितवन्तः?
हलन्त हलन्तु पुल्लिङ्गशब्दाः पुल्लिङ्गशब्दाः सुन्दरं। चतुर्थे पाठे हलन्त पुल्लिंग शब्दाः। तृतीये पाठे वयं किं पठितवन्तः? हलन्त अजन्त नपुंसकलिङ्ग शब्दाः अजन्त नपुंसकलिङ्गशब्दाः। सुन्दरं। द्वितीये पाठे किं पठितवन्तः? अजन्त स्त्रीलिङ्ग शब्दाः स्त्रीलिङ्गशब्दाः पुल्लिङ्गशब्दाः सुन्दरं। प्रथमे पाठे वयं किं पठितवन्तः? अजन्त पुल्लिङ्गशब्दाः सुन्दरं, बहु उत्तमम्। अग्रे एकतः षट् पाठपर्यन्तम् आगच्छामः। तर्हि षष्ठः पाठ एतस्य पाठ्यबन्धुः अस्ति हलन्त नपुंसकलिङ्ग शब्दाः। हाँ, एषः सारांशरूपः पाठः अस्ति। प्रथम 5 पाठानां साररूपेण भवति। 5 पाठ में आपने अजंत और हलंत के सारे शब्दों का परिचय प्राप्त किया है। जो एक लास्ट में बच गए थे नपुंसकलिंग शब्द, वो आपको यहाँ पर देखने को मिलेंगे। उदाहरण रूपेण वयं पश्यामः। अधोलिखितानि वाक्यानि पठत। सूचना अस्ति। का अस्ति सूचना? अधोलिखितानि वाक्यानि पठत। एकवचनं, द्विवचनं, बहुवचनं क्रमशः वाक्यानि सन्ति। प्रथमं वाक्यम् एकवचनस्य, द्वितीयं द्विवचनस्य, तृतीयं बहुवचनस्य। काणः। काणः इत्युक्ते चित्रं पश्यन्तु। काणः षष्ठी विभक्ति। काणस्य एकं चक्षुः। एषः मनुष्यः काणः अस्ति। काणस्य एकं चक्षुः सुन्दरम् अस्ति। काणस्य एकं चक्षुः रमणीयम् अस्ति। काणस्य एकम् एव चक्षुः भवति। काणः इति जानन्ति भवन्तः? एकनेत्रविहीन। यस्य एकं नेत्रं भवति, द्वितीयं न भवति। सर्वेषां कति नेत्राणि भवन्ति? 2 नेत्राणि भवन्ति। सर्वेषां 2 नेत्राणि भवतः। 2 नेत्राणि वा? 2 नेत्रे भवतः। अब आई गाड़ी पटरी पे। सर्वेषां 2 नेत्रे भवतः। प्रश्नः सर्वदा बहुवचने भवति। सर्वेषां कति कर्णाः भवन्ति? सर्वेषां 2 कर्णौ स्तः। 2 कर्णौ स्तः। सर्वेषां कति हस्ताः भवन्ति? सर्वेषां 2 हस्तौ स्तः। सर्वेषां कति पादाः सन्ति? सर्वेषां 2 पादौ स्तः। सर्वेषां कति दन्ताः सन्ति? सर्वेषां बहूनि दन्ताः सन्ति। 32 दन्तानि सन्ति। 32 दन्ताः सन्ति। सर्वेषां दन्ताः सन्ति। सर्वेषां कति जिह्वाः भवन्ति? सर्वेषाम् एकं जिह्वा। एका जिह्वा वर्तते। एका जिह्वा अस्ति। एका जिह्वा वर्तते। एका जिह्वा भवति। सुन्दरम्। सर्वेषां कति नासिकाः भवन्ति? सर्वेषाम् एका एव नासिका भवति। भवति। सर्वेषां कति मुखानि भवन्ति? सर्वेषाम् एकं मुखं भवति। सुन्दरम्। समीचीनं। सर्वेषां कति शब्द सर्वदा बहुवचने प्रयोगः भवति एतस्य शब्दस्य। तर्हि प्रश्नः कति मुखानि, कति हस्ताः, कति कर्णाः, कति नासिकाः इति प्रयोगः भवति। किन्तु उत्तरम् एकवचने अपि सम्भवति, द्विवचने अपि, बहुवचने। यथा यथा तत् अङ्गम् अस्ति। नासिका, जिह्वा,
ग्रीवा एकवचनम, हस्तः, पादः, कर्णः, नेत्रे एतत् सर्वं द्विवचने, हस्तौ, पादौ, कर्णौ, नेत्रे द्विवचने, दन्ताः, केशाः, अंगानि बहुवचने। तर्हि प्रश्नः बहुवचने अस्ति किन्तु उत्तरं यथा आवश्यकता अस्ति तदनुसारं भवति। यः मनुष्यः सामान्यः भवति तस्य नेत्रद्वयं भवति, द्वे नेत्रे भवतः। यः काणः मनुष्यः भवति तस्य एकं नेत्रं भवति, द्वितीयं न भवति। एकं नेत्रं भवति, द्वितीयं न भवति। एकः मनुष्यः अन्धः इति भवति, अन्धः मनुष्यः, अन्धस्य नेत्रद्वयमपि न भवति। अर्थात् यस्य एकमपि नेत्रं नास्ति, द्वौ अपि नेत्रौ न स्तः, तस्य नाम अन्धः। यस्य एकं नेत्रम् अस्ति, द्वितीयं नास्ति, सः काणः। यस्य द्वे अपि नेत्रे स्तः, सः सामान्यः मनुष्यः। यस्य त्रीणि नेत्राणि भवति, सः विशिष्टः देवता, शिवः। अस्तु, तर्हि काणस्य एकं चक्षुः। चक्षुः इति शब्दः कीदृशः? हलन्त नपुंसकलिंग शब्दः। चक्षुः शब्दः कीदृशः? हलन्त नपुंसकलिंग। हाँ, काणस्य एकं नेत्रम् एवं वक्तुं शक्नुमः वा वयं? काणस्य एकं नेत्रम् एवं वक्तुं शक्नुमः वा? आं शक्नुमः, किन्तु तत् शब्दः अजन्त अस्ति। हाँ, नेत्रं नेत्र शब्दः अकारान्त नपुंसकलिङ्गः। नपुंसकलिङ्गः अस्ति किन्तु अकारान्तः, अजन्तः। चक्षुः शब्दः अजन्तः नास्ति, हलन्त। अस्तु, काणस्य कति चक्षुंषि? काणस्य एकं चक्षुः अस्ति। एकं चक्षुः अस्ति। सुन्दर। हरिणस्य सुन्दरे चक्षुषी। हरिणस्य कति चक्षुषी? द्वे चक्षुषी। द्वे चक्षुषी अस्ति। हाँ, हरिणस्य कथं चक्षुषी? हरिणस्य सुन्दरे चक्षुषी। हाँ, कीदृक् शब्द अस्ति, तस्य प्रश्नः भवति कीदृशी चक्षुषी द्विवचने। हरिणस्य कीदृशी चक्षुषी? हरिणस्य द्वे चक्षुषी सुन्दरे चक्षुषी। तर्हि चक्षुः एकवचने, चक्षुषी द्विवचने। एकवचने किं भवति? चक्षुः। द्विवचने चक्षुषी। और बहुवचने पश्यामः, शिवस्य त्रीणि चक्षुषि। चक्षुषि अत्र क्षु ह्रस्व उ, शी दीर्घः। चक्षुंषि अत्र उ दीर्घः, उपरि अनुस्वारः अपि। बहुवचने शी ह्रस्वः, चक्षुषी द्विवचने, चक्षुंषि बहुवचने। शिवस्य कति चक्षुंषि? चक्षुंषि। काणस्य कति चक्षुंषि? एकं चक्षुः। हरिणस्य कीदृशी चक्षुषी? हरिणस्य द्वे सुन्दरे चक्षुषी। शिवस्य कति चक्षुंषि? हाँ, चक्षुः
चक्षुषी चक्षुषी एकवारं वदामः अहं वदामि भवन्तः अनुवदन्तु चक्षुः चक्षुः चक्षुषी चक्षुषी सुंदर धनुः धनुषी धनुषी सुंदर वपुः वपुषी एकं वाक्यं जातम् अग्रिमं वाक्यं पश्यामः किञ्चित् भिन्नः शब्दः कृषकः जानन्ति खलु कृषकः कृषकं जानन्ति आं महोदय कृषकस्य सद्म सदम न सद्म कृषकस्य सद्म कस्य सद्म कृषकस्य किम् कृषकस्य सद्म सद्म इत्युक्ते किम् सद्म इत्युक्ते गृहम् सद्म इत्युक्ते गृहम् कृषकस्य गृहम् पश्यन्तु दृश्यते वा कृषकस्य सद्म अस्ति वा क्षेत्रे अस्ति कृषकस्य सद्म गृहे अस्ति कृषकस्य सद्म कुत्र अस्ति क्षेत्रे अस्ति ग्रामात् बहिः क्षेत्रे अस्ति कृषकस्य सद्म सद्म कृषकस्य सद्म कृषकस्य सद्म कृषकस्य अथवा कृषकयोः द्वौ कृषकौ कृषकयोः सद्मनि एकस्य कृषकस्य एकं सद्म द्वितीयस्य कृषकस्य द्वितीयं सद्म कृषकयोः सद्मनि कयोः सद्मनि कृषकयोः सद्मनि कृषकयोः के कृषकयोः सद्मनि कृषकाणां सद्मानि कृषकाणां सद्मानि कृषकाणां कानि कृषकाणां सद्मानि कृषकाणां सद्मानि कृषकाणां कानि कृषकाणां सद्मानि सद्म सद्मनि सद्मानि सद्म इत्युक्ते गृहं सद्मनि इत्युक्ते गृहे सद्मानि अर्थात् गृहाणि अस्तु अग्रे किमपि अस्ति एषा का एषा दाम अस्ति एषा रज्जुः अस्ति अस्ति वा अजन्त स्त्रीलिंग शब्दे पठितवन्तः खलु अपरं नाम अस्ति एतत् दाम एतत् दाम एतत् अस्ति एतत् किम् अस्ति एतत् दाम अस्ति दाम अस्ति दाम अस्ति दामनि स्तः दामनि स्तः के स्तः दामनि दामनि स्तः के स्तः
दामनी स्तः दाम अस्ति, दाम अस्ति, दाम अस्ति। दामानि सन्ति, कानि सन्ति? दामानि सन्ति किमस्ति? दामानि दाम दाम अस्ति। किमस्ति? अस्ति दामनि स्तः। के स्तः? दामनि स्तः कानि सन्ति? दामानि सन्ति सन्ति। दाम, दामनि, दामानि। दामनि दामानि सुंदर। धनुः अस्ति। किमस्ति? धनुः अस्ति धनुषी स्तः। के स्तः? स्तः धनुषि सन्ति। कानि सन्ति? सुंदर। धनुः, धनुषी, धनुषि। धनुषि लेखने किंचित भेदः अस्ति। धनुषी द्विवचने, धनुषि बहुवचने। अवगच्छन्ति खलु? अस्तु। इतोपि कानिचन उदाहरणवाक्यानि पश्यामः। सूचना। एतां सूचनां पठतु, वाक्यानि पठतु। का पठति? हाँ, सद्म इत्युक्ते गृहम्। सद्म इत्युक्ते गृहम्। का पठति? अहं वदामि वा? हाँ, पद्मश्री महोदया पठतु। स्वागतम्। एतानि वाक्यानि पठत। रोगिसेवा महत् कार्यं भवति। रोगिसेवा, गोसेवा च महती कार्यं भवतः। लोकहिताय सर्वाणि महन्ति कार्याणि भवन्ति। पुरी जगन्नाथ धन्यवादः। स्वागतं। वदतु, पूर्णं करोतु। पुरी जगन्नाथस्य धाम अस्ति। पुरी द्वारका च विष्णोः धामनि स्तः। पुरी द्वारका बद्रीनाथः रामेश्वरः च धामानि सन्ति। सुन्दरं। धन्यवाद महोदय। उत्तमम्। अन्यः कः पठति? अहं पठामि सीताबेन। सीताजी, स्वागतम्। दीर्घं दाम अस्ति। दीर्घे दामनि स्तः। दीर्घाणि दामानि सन्ति। सुन्दरं। तस्य नाम किम्? बोलो। आमां, वदतु। भवतः नामनि द्वे। भगवतः नामानि अनेकानि। सुन्दरं। महत्, महत्, महन्ति। महत्, महती, महन्ति। धाम, धाम, धामनि, धामानि। महत् शब्दस्य एकवचनं, द्विवचनं, बहुवचनं। वदामः एकवारं। महत्, महत्, महती, महन्ति। धाम, धामनि, धामानि धामानि। दाम,
दाम दामनी दामानि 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 नाम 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 नामनी नामनि नामानि नामानि सद्म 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 सद्मनि सद्मनि सद्मानि सद्मानि मानि सुंदरम धनुः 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 धनुषी धनुषि धनुषि चक्षुः चक्षुः चक्षुषी चक्षुषि सुंदरम बहु उत्तमम् पश्यन्तु अत्र शब्दाः सन्ति केचन परिचयरूपेण मुख्यरूपेण हलन्त शब्देषु ये नपुंसकलिङ्ग शब्दाः सन्ति तत्र कतिविधाः शब्दाः इति वयम् अग्रिमपृष्ठे पश्यामः सम्यक् अस्ति एतान् शब्दान् वयम् अवधाने स्थापयामः ध्यान रखेंगे आगे जो पृष्ठ है इसके ऊपर स्पष्टता की गई है कितने प्रकार के शब्द होते हैं हलंत में। पृष्ठ संख्या 74 पाठ्यबिंदुः हलंत नपुंसकलिंग शब्दाः हलंत नपुंसकलिंग शब्दाः अत्र मुख्यरूपेण पंचविधाः एकविधः द्विविधः त्रिविधः चतुर्विधः पंचविधः पंचविधाः शब्दाः सन्ति। एकवारम् अहं वाचयामि तकारान्त तकारान्त दकारान्त दकारान्त नकारान्त नकारान्त कारान्त त वर्गे त्रीणि त द न त वर्गस्य त्रीणि अक्षराणि तकारान्त दकारान्त नकारान्त सम्यक् अपि च मूर्धन्य शकारान्त शकारान्त कारान्त तथा दन्त्य सकारान्त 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 एवं आहत्य पंचविधानि पंचप्रकारकाणि प्रातिपदिकानि अथवा पंचप्रकारकाः शब्दाः सन्ति। तान् शब्दान् वयम् अत्र पश्यामः। एतान् शब्द प्रथमं तकारान्तानि प्रातिपदिकानि प्रथमं प्रातिपदिकमस्ति अग्रे प्रथमा विभक्त्याः एकवचनं द्विवचनं बहुवचनं एकमेकं वाक्यं वदामः वयं प्रथमम् एकवारं प्रातिपदिकं वदामः प्रथमा विभक्ति रूपाणि वदामः अनन्तरं वाक्यमपि वदामः। वाक्यं वक्तुं प्रथमा विभक्त्याः प्रयोगं कुर्मः तर्हि सामान्यः धातुः अस्ति अस् अथवा भवति। अत्र वयम् अस् इति क्रियापदस्य प्रयोगं कृत्वा वाक्यं वदामः। कः प्रयत्नं करिष्यति प्रथमं प्रातिपदिकम् अनन्तरम् एकवचनं द्विवचनं बहुवचनम् अनन्तरं वाक्यम्। अश्विनी महोदय श्वेता महोदय अहं वदामि मीनाक्षी रमेश महोदय स्वागतम्। प्रथमं प्रातिपदिकम् एक द्वि बहुवचनस्य रूपाणि प्रातिपदिकं जगत् प्रथमा एकवचन जगत् द्विवचनं जगति बहुवचन जगन्ति। सुंदरम्। वाक्यम् एकवचने वाक्यं जगत् अस्ति सुंदरम्। द्विवचनं जगति स्तः बहुवचने जगन्ति सन्ति। सुंदरम्। पश्यन्तु वाक्यम् अभवत्। द्वितीय शब्द अस्ति बृहत्। जगत् शब्दस्य अर्थं भवन्तः जानन्ति। जगत् इत्युक्ते संसारः विश्वम्। बृहत् बृहत् शब्दस्य रूपाणि कः वदति? प्रयत्नं करोमि। आमाम् अवश्यम्।
बृहत् प्रातिपदिकम् एकवचने बृहत्, द्विवचने बृहति, बहुवचने बृहन्ति। गिरिः बृहत् अस्ति, गिरिः बृहति स्तः, गिरयः बृहन्ति सन्ति। सुन्दरं, बहु उत्तमम्, उत्तमः प्रयत्नः, अभिनन्दनम्। अत्र पश्यन्तु, बृहत् इत्युक्ते बड़ा, विशालम् इति अर्थः। बृहत् शब्दः कस्मिन् लिङ्गे अस्ति? पुंसकलिङ्गे। नपुंसकलिङ्गः। समीचीनं। बृहत् शब्दः नपुंसकलिङ्गे अस्ति, पुनः विशेषणम् अस्ति। अतः यदा वयं विशेषणं वदामः तर्हि बृहत् शब्देन सह यः शब्दः अस्ति सः अपि नपुंसकलिङ्गे भवति। नपुंसकलिङ्ग शब्दस्य विशेषणं भवति, तदा बृहत् इति प्रयोगः भवति। तर्हि वयं नपुंसकलिङ्गं शब्दं स्वीकृत्य वाक्यं वक्तुं शक्नुमः वा? गिरि इति पुल्लिङ्गे खलु? हाँ, तर्हि नपुंसकलिङ्गे कः शब्दः सम्भवति? जगत् भवति, सद्म भवति, जगत् भवति, गृहं भवति। नाम शब्द दक्षिण भारतीया भवन्ति, तेषां नाम पश्यन्तु, नाम बृहत् अस्ति। एपीजे अब्दुल कलाम, किं नाम आसीत्? अब्दुल पाकीर जैनुलब्दीन अब्दुल कलाम। अबुल फकीर जैनुलब्दीन, नाम बृहत् अस्ति। इतोपि दक्षिण भारतीयाः ये अस्माकं बान्धवाः सन्ति, तेषां नाम बहु बृहत् भवति। नामनि बृहति स्तः, हाँ, नामानि बृहन्ति सन्ति। तर्हि बृहत् शब्दस्य प्रयोगं कुर्मः, येन सह कुर्मः सः शब्दः नपुंसकलिङ्गे भवतु। उत्तमः प्रयत्नः। अग्रे महत् शब्दः अस्ति, बृहत् महत् अर्थः समानः। अत्रापि शब्दः विशेषणरूपेण भवति, अतः यस्य विशेषणं वदामः सः शब्दः अपि नपुंसकलिङ्गस्य भवतु। कः प्रयत्नं करोति? महत् कार्यम् अस्ति, सुन्दरं। महती कार्ये स्तः, सुन्दरं। महन्ति कार्याणि सन्ति। सुन्दरं, बहु उत्तमम्। अग्रे अस्ति शकृत् शब्दः। शकृत् शब्दस्य अर्थः भवति पक्षिणां विष्टा मलं। श पश्यन्तु, कः श अस्ति? तालव्य श, शकृत्। एतस्य अर्थः भवति विष्ठा मलं। कः वदति वाक्यम् एतस्य? शकृत् पतति, शकृति पततः, शकृन्ति पततः, शकृन्ति पतन्ति। पतन्ति। समीचीनं, सुन्दरं। दिव्यत्, दिव्यत् इति शब्दः अस्ति, एतस्य अर्थः भवति प्रकाशित होता हुआ, प्रकाशमानम्। हाँ, कः वदति एतस्य वाक्यं? विशेषणरूपेण अस्ति एषः शब्दः अपि। दिव्यत् शब्दः विशेषणरूपेण। कः वदति वाक्यम्? अहं वदामि। आमां, वदतु। चन्द्र रात्रौ चन्द्रं दिव्यत् अस्ति। सुन्दरम्। रात्रौ नक्षत्रौ दिव्यति स्तः। सुन्दरम। तारा को क्या बोलते हैं? तारकम। रात्रौ तारकम तारकानि शकृन्ति दिव्यन्ति सन्ति। सुन्दरम, बहु उत्तमम्। चन्द्रः शब्दः पुल्लिङ्गे, किन्तु नक्षत्रं तारकम् इति नपुंसकलिङ्गे। रात्रौ नक्षत्रं दिव्यत् अस्ति अथवा दिव्यत् भवति। अस्ति मतलब आज के लिए है, भवति इत्युक्ते नियमितं भवति। अद्य अपि अस्ति, ह्यः अपि आसीत्, प्रतिदिनं भवति। अत्र शाश्वत सत्यं, शाश्वत वर्तमानकाल।
हाँ, नक्षत्रम दिव्यत् अस्ति अद्य प्रतिदिनं भवति। अद्य नक्षत्रे दिव्यति स्तः। अद्य आकाशे बहूनि नक्षत्राणि दीव्यन्ति सन्ति। एतेषाम् अर्थः प्रयोगः च स्पष्टः खलु? आम् आं महोदय। हाँ, वस्तुतः एषः अभ्यासः प्रातिपदिकस्य पुनः एकवचन द्विवचन बहुवचनस्य, किन्तु वयं वाक्येन सह अभ्यासं कृतवन्तः। अतः यदा वयं वदामः जगत् प्रातिपदिकं, तत्कालं मनसि जगत् जगति जगन्ति इति आगच्छतु। नेक्स्ट स्टेप, जगत् इति यदा वयं वदामः तर्हि मनसि किम् आगच्छतु? जगत् जगति जगन्ति। हाँ, संगणके एकं शब्दं क्लिक कुर्मः, ओपन भवति फाइल। हाँ, जगत् इति वदामः, प्रथमा विभक्ति पूर्णा, जगत् जगति जगन्ति। यदा वयं जगत् जगति जगन्ति इति वदामः तदा जगत् अस्ति, जगति स्तः, जगन्ति सन्ति एवं बोधः भवतु, एवं कल्पना मनसि भवतु। जगत् बृहत् अस्ति, जगति बृहति स्तः, जगन्ति बृहन्ति सन्ति। अर्थः स्पष्टः एतस्य वाक्यस्य, एतेषां वाक्यानां? अपरमपि वाक्यं भवति जगत् महत् अस्ति, कार्यं महत् अस्ति। एवमेव जगत् लघु अस्ति वा महत् अस्ति? लघु अस्ति। जगत् लघु अस्ति? जगत् महत् अस्ति। जगति कथं स्तः? जगति महती स्तः। महती स्तः। जगन्ति कथं सन्ति? जगन्ति महन्ति सन्ति। हाँ, अत्र जगन्ति महन्ति दीव्यन्ति इति क्रियापदं नास्ति। अत्र नपुंसकलिङ्ग शब्दानामपि तथैव रूपं भवति इति अवगमनम् आवश्यकम्, इति ध्यानम् आवश्यकम्। एकः इतोपि शब्दः अस्ति दकारान्तः। दकारान्ते बहु अधिकाः शब्दाः न सन्ति। अस्माकं पाठ्यक्रमे अत्र अधुना एकः एव शब्दः अस्ति हृद्। हृद् शब्दस्य अर्थः कः भवति? हृदयम्। हृद् शब्दस्य अर्थः हृदयम्। कः अर्थः? हृदयम्। हाँ, हृदयम् इति शब्दः अस्ति एव अकारान्त नपुंसकलिङ्गे। द्वितीयं नाम तस्य एव अस्ति हृद्। हृद् हार्ट। हार्ट अनुकूलम् अस्ति तर्हि हार्ट, दुःखितं करोति तर्हि हर्ट। हर्ट करता है। सत्यम? हर्ट अपि कुत्र भवति? हार्ट मध्ये एव भवति। हाँ, अस्तु। हृद्। हृद् शब्द दकारान्त, किन्तु प्रथमा एकवचने त भवति। हृत्। किं भवति? हृत्। द्विवचने हृद् और ई, हृदि। दिव्यत् और ई, शकृत् और ई, बृहत्, जगत्, सर्वत्र ई एक्स्ट्रा आगच्छति। दिव्यत् दिव्यति, हृत् हृदि, महत् महति, बृहत् बृहति। अस्तु। बहुवचने शकृत् शकृन्ति, महत् महन्ति, बृहत् बृहन्ति, हृत् हृन्दि। दकारान्त अस्ति, अतः हृदि तस्मात् पूर्वं मध्ये न आगच्छति। हृन्दि अंतिम अक्षरात् पूर्वं न। दिव्यत् दिव्यति और अंतिम से पहले न। दिव्यन्ति। एतत् एषा व्यवस्था स्पष्टा अस्ति वा? शब्द है महत्। बहुवचन में क्या करना है? ह्रस्व ई लगाना, महत् और ई, महति। और अंतिम अक्षर जो है उससे पहले न, तो महति महंती, दिव्यति दिव्यंती, जगन जगति जगंती, हृत। अब हृत में शब्द हृद है तो हृदि बनेगा।
और अंतिम अक्षरात् पूर्वं न, रुन्दी। तकारांत दकारांत कृते एषः नियमः समानः। तद अग्रे अस्ति नकारांत शब्दः। नकारांत है, उसका कैसे प्रयोग होता है पश्यामः। कर्मन् प्रातिपदिकम् अस्ति कर्मन्, अंतिम न जो है वो बोला नहीं जाएगा, एक वचने। कुत्र? एक वचने। कर्मन् कर्म, धामन् धाम, व्योमन् व्योम, सामन् साम, दामन् दाम, सद्मन्। सद्म। ओ, अब पता चला, सद्म शब्द नकारांतः। लाइट हुई? अच्छा, तो अब पता चला। भवतः नाम किम, नाम शब्द विसर्गः किमर्थं नास्ति? नाम शब्द नकारांत अस्ति। नामन्। ओ, ये बात थी क्या? अच्छा। नामन् प्रातिपदिकं किम अस्ति? नामन्। प्रथमा एकवचनं नाम, नपुंसकलिंग अस्ति, हलन्त अस्ति। अतः अत्र नामः भवतः नामः किम् एवं प्रश्नः नास्ति। भवतः नामः कः इति प्रश्नः नास्ति। नाम किम्, नपुंसकलिंग। स्पष्टम्? आम्, हाँ। कर्म, कर्मः भवति अथवा कर्म? कर्म। कर्म, विसर्गः नास्ति। किमर्थं? नकारान्तः शब्दः। किमर्थं? नकारांत शब्दः। हाँ, कर्मन शब्द अस्ति, एक वचने, न हटा दीजिए। कर्म। धामन शब्द कथम भवति रूपम एक वचने? धाम, व्योमन व्योम, सामन साम, दामन। दाम, हाँ, ये हिंदी फिल्मों वाला दामन नहीं है, दामन शब्द। नामन नाम, सद्मन। सद्म। हाँ, इतोपि शब्दान् वयं पश्यामः। कर्म शब्दस्य अर्थं भवन्तः जानन्ति खलु? कर्म। आम्। हाँ, धामन शब्द, धाम शब्दस्य अर्थं जानन्ति वा? गृहम्, तद्धाम परमं मम। भगवान कृष्णः वद। धाम इत्युक्ते स्थानम्, स्थानम्, आरोग्य धाम, चतुर्धाम, चार धाम। चतुर्धाम नाम यात्रा। धाम इत्युक्ते स्थान, आश्रयः, निवास स्थानम्, स्थान इति अर्थः। व्योमन, व्योम शब्दस्य अर्थः कः? आकाश, आकाशम। वाह पंडिता। सामन, साम इत्युक्ते किम्? सामवेदः, हाँ, सामवेदः। वेद मंत्राणाम् एकः प्रकारः सामगानम्। गेय मंत्राणां नाम अस्ति साम। दामन, दामन, दामन अथवा दाम इत्युक्ते किम्? रस्सी, रज्जुः, अच्छा। सब्जी के क्या दाम है, पेट्रोल के क्या दाम है, बहुत बढ़ रहे दाम, वो दाम नहीं है। दाम इत्युक्ते रज्जुः। रज्जुः, शर्मन, शर्मन इत्युक्ते शर्म, सुख, सुखम। शर्मन इत्युक्ते सुखम। शर्म शब्द से कः अर्थः? सुखम, सुखम। वेश्मन, वेश्म शब्द से कः अर्थः? वेश्मन इत्युक्ते गृहम। सद्मन वेश्मन द्वयोः अर्थः गृहम। नामन, नाम शब्द से अर्थं भवन्तः जानन्ति एव। वेश्मन तथैव अस्ति सद्मन। सद्मन, सद्मन इत्युक्ते अपि गृहम्। गृहम्, अग्रे अस्ति वर्मन, वर्मन इत्युक्ते कवचम्। वर्मन इत्युक्ते कवच, रक्षा कवच। कवचम कुंडलम च। कर्णः दत्तवान् आसीत् खलु? सूर्यः कर्णाय दत्तवान्। कर्णः कस्मै दत्तवान्, दानं कृतवान् आसीत्? आम्, इन्द्राय। हाँ, भिक्षुकरूपेण आगतवान् आसीत् खलु? हाँ, तर्हि कवचं यद् युद्धसमये रक्षार्थं धारयामः तत् वर्म भवति। अस्तु,
तर्हि एतेषां रूपाणि कथं भवन्ति इति वयं पश्यामः। कर्मन् प्रातिपदिकम् एकवचनं तु स्पष्टं, नकारं दूरे करोतु। कर्मन् कर्म, धामन् धाम, व्योमन् व्योम, वेश्मन् वेश्म सद्मन् सद्म वर्मन् वर्म शर्मन्। शर्म एकवचनं सरलमस्ति। द्विवचने किं कुर्मः? द्विवचनमपि सरलमस्ति। पश्यन्तु, जो शब्द है उसके पीछे दीर्घ ई लगाना है और कुछ नहीं करना। दामन दामनी, सामन सामने कर्मन कर्मणि वेश्मन वेश्मनि सद्मन सद्मनि वर्मन। वर्मणि। हाँ, 3 शब्द है, वहां पर थोड़ा सा परिवर्तन है, 2 रूप बनते, पर हम बाद वाले रूप को एक बार साइड में रखते हैं। एक्स्ट्रा की जो अतिरिक्त चिंता अस्ति तद्दूरे कुर्मः ताम चिंताम। धामन धामनी, धामन धामनि व्योमन व्योमनि नामन। नामनि। हाँ, अत्र अंतिम से पहले, न से पहले जो अ है उसको हटा भी दिया जाता है। तो धामनी धामनी, व्योमनी व्योमनी, नामनी नामनी, रूपद्वयं भवति। वयम् एकं स्मरामः। चलति वा? अधुना प्रारंभे सरलता। याद करने के लिए एक रखते हैं, लेकिन अब हमने पढ़ लिया है, सामने कहीं पर धामनी लिखा आए तो आप पहचान तो सकते हैं ना, किम वचनम। द्विवचनम्। हाँ, आ गया तो पहचानना है। आपकी ओर से लिखने के लिए धामनी नामनी व्योमनी लिखामः तर्हि समानं भवति, स्मरणे क्लेशः न भवति। सत्यं खलु? एकवचनं सरलम् अस्ति अथवा द्विवचनम्? द्वयोः दोनों सरल। एकवचने नकारं दूरे कुर्मः, द्विवचने नकार मध्ये दीर्घ ईकारं स्थापयामः। नपुंसकलिंग शब्दानाम् एषा विशेषता अस्ति। हलंत जो नपुंसकलिंग है उसकी ये विशेषता है, द्विवचन में हमेशा दीर्घ ई आएगा। वस्तु वस्तुनी वस्तूनी, वहां भी आता है। मधु मधुनी मधुनी, दधि दधिनी दधीनी, अस्ति अस्तिनी अस्तिनी, किंतु उसको एक बार थोड़ा साइड में रखते हैं। अत्र हलंत शब्देषु तो सर्वत्र ई दीर्घ अस्ति। बहुवचने सर्वदा ह्रस्व ई भवति। धाम धामन शब्द तो आनी, बहुवचने किं भविष्यति? आनी। धाम धामानि, व्योम व्योमानि साम सामानि दाम दामानि वेश्म वेश्मानि सद्मानि सद्मानि। यत्र रेफः आगच्छति तत्र न स्थाने अण भवति। कर्म कर्माणि शर्म शर्माणि वर्म वर्माणि नाम नाम। नामानि अत्र रेफः नास्ति, नामानि। सुन्दरं। कः वदति पृष्ठतः बालकः? नामानि। भवतः कति नामानि? हाँ, एकं नाम। मम एकं नाम। मम एकं नाम विमानः। सुन्दरम्। हाँ, तर्हि कर्म कर्मणि कर्माणि। अधुना एकवचनम् अहं प्रातिपदिकं वदामि, भवन्तः एकवचनं द्विवचनं बहुवचनं वदन्तु। पश्यन्तु, पढ़ने से पहले कितना डर था, अरे हलंत शब्द कितने कठिन होते हैं। अधुना किमपि नास्ति। कर्मन् एकवचनं द्विवचनं बहुवचनं। कर्मणि कर्माणि धाम धामन् हाँ, धाम्नि इति वयं न वदामः। अधुना धाम्नि व्योम्नि द्वितीयं रूपं न वदामः। अग्रे अहं पुनः अभ्यासं कारयिष्यामि एतस्य।
अधुना त्यक्त्वा चलामः। आगच्छति तर्हि स्मरामः। तो वयं स्वपक्षतः एवमेव चलामः। हाँ, धामन धाम धामनि धामानि व्योमन व्योमानि सामन दामन सुंदरम वेश्मन विष्मानि नामन नामानि सद्मन सद्मानि कर्म कर्माणि शर्मन कर्माणि वर्मन वर्माणि सुंदर। एतानि त्रीणि तकारांत दकारांत एक जैसे है, नकारांत थोड़े से अलग। हाँ, एतत् अस्ति अग्रे शकारांत मूर्धन्य शकारांत। हविष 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 वपुष धनुष आयुष चक्षुष एते मूर्धन्य शकारांताः शब्दाः। हविष श से पहले ई है। हविष अत्र श से पहले ई। वपुष धनुष आयुष चक्षुष अत्र श से पहले उ एवं भेदद्वयम्। हविष मूर्धन्य श अस्ति एकवचने विसर्गः भवति। किं भवति? मूर्धन्य श। हाँ, सामान्य यदि दन्त्य स अस्ति तस्यापि विसर्गः एव भवति, किन्तु तद् अनन्तरं पश्यामः वयम्। अधुना मूर्धन्य श विषये पश्यामः। हविष एक वचने हविष हविः। वपुष तर्हि वपुः दृष्ट्वा ज्ञानं भवतु। वपुः इति वपुष प्रातिपदिकम् मूर्धन्य श। धनुः धनुष। चक्षुः आयुः एते पंच एव शब्दाः सन्ति। अधुना भवतां पाठ्यक्रमे अधिकाः न सन्ति। परिचयार्थं हविः प्रातिपदिकं किम्? हविष। अधुना अहं प्रातिपदिकं वदामि, भवन्तः मूर्धन्य श अस्ति तस्य स्थाने विसर्गं वदतु। हविष वपुष धनुष आयुष चक्षुष चक्षुः। हविष इत्युक्ते हविः। हविः हवन यदा कुर्मः, होम अग्निहोत्रं यज्ञं कुर्मः, तत्र यद् द्रव्यस्य प्रयोगः यस्य द्रव्यस्य प्रयोगः भवति तस्य द्रव्यस्य नाम भवति हविः। सामग्री हवन के लिए सामग्री वगैरह यूज होती हैं जो अंदर डाली जाती हैं, हवन सामग्री, उसको हवि ही बोलते हैं। घी सहित जो भी द्रव्य उसमें होम किए जाते हैं उनको हवि ही कहा जाता है। वपुष इत्युक्ते शरीरम। वपुष इत्युक्ते किम? वपुष इत्युक्ते शरीरम। वपुष इत्युक्ते शरीरम। आयुष इत्युक्ते भवन्तः जानन्ति वा? आयुः। हाँ, आयु शब्द से आयुर्वेद अनुसारम अर्थः भवति जन्म से लेकर मृत्यु तक का समय। हिंदी भाषा में हम प्रयोग करते हैं आयु। मेरी आयु कितनी है, आपकी आयु कितनी है, हम आयु पूछते हैं। वस्तुतः वो आयु नहीं है, वो वय है। उसके लिए शब्द है वयः। क्या शब्द है? वयः।
हाँ, वयः का मतलब है अब से पहले, अब तक कितनी बीत चुकी है उसको वयः बोलते हैं। और आयु का मतलब जो बीत चुकी है प्लस जितनी बाकी है उसको आयु बोलते हैं। पर हिंदी में हम आयु बोलते हैं जो बीत चुकी उसी को, बाकी है उसको आयु में नहीं गिनते। मेरी आयु 15 साल है तो 15 साल का मतलब है 15 बीत चुके हैं। पर संस्कृत के अनुसार 15 साल बोलेंगे तो टोटल 15 है, अब 15 बीत चुके तो अब आगे कुछ भी बचा नहीं है। तर्हि संस्कृत भाषायां किंचित भिन्नः अर्थः भवति, किंतु वयम् एतस्मिन् बहु अंतः न प्रविशामः, बहुत डीप में नहीं जाएंगे अभी। आयुष इत्युक्ते आयुः, चक्षुष चक्षुः इत्युक्ते नेत्रम् नेत्रम्। हाँ, एकवचनम् अस्ति विसर्गः भवति, हविष् हविः, वपुष् वपुः। सरलम् अस्ति वा कठिनम्? सरलम् सरलम् अस्ति। किंचित अभ्यासः आवश्यकः। सकार अस्ति तर्हि विसर्गः, नकारः अस्ति तर्हि लोपः, इतना याद रखना पड़ेगा। द्विवचने किमपि कष्टं नास्ति। कर्मन् कर्मणि, वर्मन् वर्मणि, सद्मन् सद्मनि। सद्मन् के अंदर ई ऐड किया था, जोड़ दिया था। सत्यम खलु? अत्रापि वपुष् वपुषी, दीर्घ ई। सरलम खलु? आम् धनुष धनुषी चक्षुष चक्षुषी यत् प्रातिपदिकम् अस्ति अन्ते दीर्घ ईकारं स्थापयामः। द्विवचनम् अत्यन्तम् अत्यन्तं सरलं, किंचिदपि परिवर्तनं नास्ति कुत्रापि। जगत् जगति, हृद् हृदि, सद्मन् सद्मनि, वर्मन् वर्मणि, हवि हविषि। हाँ, बहुवचने अस्ति हविष शब्द अस्ति, इकार स से पहले ई है तो उस ई के ऊपर अनुस्वार लग जाएगा, दीर्घ हो जाएगा। हवीन और शी जो है वो ह्रस्व हो जाएगा, हवींशी। वपुष में ऊ है, आयुष धनुष में ऊ है तो वो ऊ दीर्घ भवति, उकारः दीर्घ भवति। धनुष धनुषि, आयुष आयुषि, चक्षु चक्षुषि। श से पहले जो अक्षर है वो दीर्घ हो जाता है। अ है तो आ हो जाएगा, ऊ है तो ऊ हो जाएगा, ई है तो ई हो जाएगा। सामान्य है ऐसा नियम बहुवचने। अंतिमम अक्षरम सर्वदा ह्रस्व इकारः भवति। अंतिम अक्षरम सर्वदा ह्रस्व इकारः भवति। प्रयत्नं कुर्मः वक्तुम्। हविष हविषि, हविष हवीषि धनुष धनुषि वपुष वपुषि चक्षुष। चक्षुषि। हाँ, चक्षुष में ऊ दीर्घ क्यों किया? सकारात् पूर्वम ऊ अस्ति। हवीषि अत्र इकारः दीर्घः किमर्थम्? शकारात् पूर्वम अक्षरः ई अस्ति, जो अक्षर है उसी को दीर्घ करना है। ई है तो ई को, ऊ है तो ऊ को और अ है तो अ को। कर्तुं शक्नुवन्ति? हाँ, तर्हि एषः एव नियमः अग्रे अपि अस्ति सामान्यः। पयस् मनस् तपस् यशस्, अत्र चत्वारः शब्दाः सन्ति सकारान्तः। किमन्तः शब्दाः? शकारान्तः सकारान्तः, सकारान्तः सकारान्तः। सकारान्तः चत्वारः शब्दाः सन्ति। तर्हि सकारांत शब्द एकवचने सामान्यः नियमः वपुः विसर्गः, आयुः विसर्गः। तथैव पयः सकार अस्ति तदापि विसर्गः भवति। पयस् पयः, मनस् मनः तपस् तपः यशस्। यशः। कर्तुं शक्नुवन्ति न? हाँ, मूर्धन्य तथा दन्त्य एतयोः कृते नियमः अस्ति। यदि तालव्य शकार अस्ति तर्हि तस्य कृते नियमः भिन्नः, किन्तु अत्र नपुंसकलिङ्गे तालव्य शकार नास्ति। दिश् शब्द आसीत् तत् दिक् इति भवति। तालव्य श दिश् दिक्,
किन्तु सः स्त्रीलिङ्गशब्दः अत्र नास्ति। तर्हि स एकवचने विसर्गः, द्विवचने अन्ते किं योजयामः? दीर्घ ई दीर्घ इकारान्त कारान्त दीर्घ इकारान्त। मनस मनसि पयस पयसि तपस तपसि यशस। यशसि। सुन्दरम्। यशसि इत्युक्ते द्वे यशः, द्वे यशसि। मनसि इत्युक्ते किम्? द्वे मनसि द्वे मनः अथवा द्वे मनसि, दो मन। तपसि द्वे तपसि हाँ, द्वे तपसि। कविकर्म, हाँ? काव्यम कविकर्म तथा स्वाध्यायः अथवा अध्ययनं द्वे तपसि स्तः। तपसि इत्युक्ते द्वे। हाँ, बहुवचने नियमः सामान्य अस्ति, अन्तिमम् अक्षरम् अस्ति तत्र ह्रस्व ई आगच्छति। ह्रस्व ई से पहले न आता है, लेकिन स है इसलिए वो अनुस्वार लिखा जाएगा। स है ना, इसलिए वो अनुस्वार लिखा जाएगा। जगत जगंती त था तो वहां न लिखते थे, अब यहाँ स में वो न नहीं लिखा जाता है, अनुस्वार लिखा जाएगा। और तीसरा नियम क्या है, यहाँ पर दीर्घ भी होता है, अ है तो उसको दीर्घ हो जाएगा आ। तो पयस पयांसी, स के अंदर ई लगा तो, स के अंदर ई लगा तो पयसी, फिर अ को दीर्घ हो गया आ, पयासी। और स ई से पहले न लग जाता है द्वार, तो पयांसी। पयस पयांसी। मनस मनसि यशस यशांसि तपस। तपांसि। समीचीनम्। अत्र एतत् भवतां कृते स्पष्टम् अस्ति इति अहम् अनुमानं करोमि। आम् अथवा न? हाँ, स्पष्टम् अस्ति। वचस् शब्दः नपुंसकः अस्ति। आमां सत्यं। वाक् शब्दः स्त्रीलिङ्गे। हाँ, वचांसि वचः वचसि वचांसि, सत्यं, वचांसि। सम्यक् अवगतवती। हाँ, इतोपि शब्दाः सन्ति अत्र अभ्यासकार्यमस्ति 31। अत्र वयम् उपरि अभ्यासं कृतवन्तः, तस्य आधारेण एकवचनं द्विवचनं बहुवचनं पश्यामः, दृष्ट्वा तस्य प्रातिपदिकं किं किमन्तः इति अभ्यासं लेखितुं शक्नुमः वा? आम् अथवा न? आम् एकवचनं द्विवचनं बहुवचनं सम्मुखे अस्ति, अन्तनिर्देशः तथा प्रातिपदिकनिर्देशः कर्तुं शक्नुमः। नवम शब्दं पश्यन्तु, अहः अहनि अहानि। अत्र किञ्चित् भेदः अस्ति। ये अपवाद नियम है, अहः अहनि अहानि। इसमें जो अहनि अहानि इस शब्द को देखिए, अंतिमम व्यंजनम किम अस्ति? अहः शब्द है वो विसर्ग दिख रहा है, वो सकारांत नहीं है, नकारांत है। ये उस नियम का एक अपवाद है। बाकी सब जो है समान है, एक यहाँ पर आपको गड़बड़ हो सकती है। ये एक अपवाद नियम है। अहः अहः विसर्ग देख के ये सकारांत अनुमान नहीं करना है। द्विवचन और बहुवचन को देखिए, न है अहनि अहानि, तो ये नकारांतः शब्द अस्ति। नामन नाम नामनि नामानि, कर्म कर्मणि कर्माणि, सद्म सद्मनि सद्मानि, उनका उस नियम का ये एक वचन में यहाँ पर अपवाद है। अहः, इसको आप लिख लीजिए, मैं ही लिखवा देता हूँ। अहः प्रातिपदिकम् अस्ति अहन्। किम प्रातिपदिकम्? अहन्। और अंत निर्देशः नकारान्तः। हाँ, अहन् शब्द से अर्थः कः भवति, कोऽपि जानाति वा? दिवस दिवस दिवस। एतस्य प्रयोगः भवति मध्याह्नः, पूर्वाह्नः, अह्नः दिन का मध्य भाग मध्याह्नः, दिनस्य पूर्व भागः पूर्वाह्नः, दिनस्य अपरः दूसरा भाग आफ्टरनून अपराह्नः, सप्त दिनानां समाहारः अथवा समूहः सप्ताहः भवति खलु?
आम महोदय। अच्छा, ये बात थी। सप्ताह में अह शब्द अब समझ में आया। 7 दिनों का समूह। पश्यन्तु। शनैः शनैः यथा ज्ञानं वर्धते तथैव तथैव अनुभवः अपि वर्धते। सप्ताह कितने कब से सुनते आ रहे हैं, लेकिन उसकी स्पष्टता अब जाके हो रही है कि सप्ताह में 2 शब्द है, सप्त अधिकम अह। अह मतलब दिन। सप्ताह नाम ऐसे ही नहीं रख दिया है, सार्थक नाम है। तो बहुत सारे शब्द यथा यथा वयं स्वाध्यायं कुर्मः, अग्रे अग्रे पठामः, तथा स्पष्टता भवति। पूर्वाह्नः, मध्याह्नः, उत्तराह्नः, अपराह्नः, अत्रापि अहन् शब्दः दिनवाचकः। सम्यक्। अग्रे अभ्यासः अस्ति 32। द्विवचनं तथा बहुवचनं लिखामः। एकवचनं लिखितम् अस्ति। प्रथमः शब्दः अहः। द्विवचनं किम्? अहनि अहनि, अहानि चतुर्थं शब्दं पश्यतु, कर्म। कर्मणि कर्माणि षष्ठः शब्दः आयुः। आयुः आयुषि आयुषि द्वितीयः शब्दः पयः। हाँ, सुन्दरम्। अभ्यासं कर्तुं शक्नुवन्ति सर्वे। अभ्यासं लिखामः तदा मौनेन न लिखामः। एषः भाषाभ्यासवर्गः। अभ्यासं कृत्वा वयं लिखामः भाषा, तर्हि वयम् एतस्य यथा अस्ति पक्ष्मन्, सत्यं, पक्ष्म शब्दः नकारान्तः। पक्ष्म, पक्ष्मणि, पक्ष्माणि, पक्ष्मन् इति प्रातिपदिकं। सत्यं, सर्वथा सत्यमस्ति। पक्ष्म, पक्ष्मणि, पक्ष्माणि। अग्रे अस्ति दारु दिव्यत् भवति, दारुणी दिव्यति भवतः, दारूणि दिव्यन्ति भवन्ति। अक्षय महोदय लिखित सम्यक् सन्ति वाक्यानि। अग्रे अस्ति वाक्यपूर्तिः। मध्ये रिक्तस्थानम् अस्ति। कोष्ठके स्थितस्य शब्दस्य उचितं रूपं लिखन्तु। उचितेन रूपेण अथवा उचितरूपेण रिक्तस्थानं पूरयत। नारीणां रिक्तस्थानं कोमलानि भवन्ति। मनस् इति शब्दः अस्ति। कोमलानि बहुवचनमस्ति, भवन्ति बहुवचनमस्ति, अतः मनांसि। क्रियापदं पश्यामः अथवा तस्य विशेषणं, तद् दृष्ट्वा वयं वाक्यपूर्तिं कुर्मः। नारीणां मनांसि कोमलानि भवन्ति। एकवचने भवति तर्हि कोमलं भवति, तर्हि कथं भवति वाक्यं? कोमलं भवति। नारीणाम् इति एकवचनं मास्तु, तद् बहुवचने एव चलति, चिन्ता नास्ति। नारीणां मनः कोमलं भवति। बहुवचने अस्ति, एकवचने कृतवन्तः, अधुना द्विवचने नारीणां शब्दं तथैव स्थापयामः। सुन्दर। नारीणां मनसि कोमले भवतः। सम्यक् खलु? एवमेव अग्रे वाक्यपूर्तिं कुर्मः। नूतनः शब्दः अस्ति तर्हि वदामि। मनस्, धनुष्, चक्षुष्, अहन्। सर्वेषां रूपाणि जानन्ति एव। सद्मन्, सरस्, कर्मन्, मनः, पयस्, हविष्, वेश्मन्। अर्थं जानन्ति? चेतस् महोदय। चेतस् इत्युक्ते चित्तः, चित्तं, मनः। मनस्य ये पर्यायवाची। चेतः वैसे 2 तरह का होता है, चेतनावान मन, किंतु अत्र भेदम न स्वीकुर्मः। सामान्य रूप में चेतः, चित्त, मन का ही दूसरा नाम लेके चलते हैं। चेतस, धामन, तपस, धनुष, आयुष, वचस, व्योमन। कर्तुं शक्नुमः खलु अभ्यासम्?
आं महोदय। तर्हि अत्र पर्यन्तम् एव वयं स्थापयामः। अग्रे पाठः अस्ति। एतं पाठं वयं स्वयम् एकवारं पठामः। अहं वर्गे कमपि पठितुं वदामि, भवान् वदतु, भवती पठतु, तर्हि पठने क्लेशः न भवतु। भवन्तः गृहे यदि अभ्यासं न कुर्वन्ति, साक्षात् अत्रैव पठन्ति, अत्र आगत्य एव पठन्ति, तर्हि पुनः पठने क्लेशः भवति। अतः वयं पठनस्य पूर्वाभ्यासं कुर्मः। एतं पाठम् एकवारं न, द्विवारं न्यूनातिन्यूनं पठामः। कवयः क्रान्तदर्शिनः। कवयः इति कीदृशः शब्दः? किं लिङ्गं, कः पुरुषः, किं वचनम् इत्यपि चिन्तनं कुर्मः। पाठस्य शीर्षकः क्रान्तदर्शिनः। किं प्रातिपदिकं कः वदति? अहं वदामि आचार्य। क्रान्तदर्शिन्। सुन्दरम्। अर्थं न जानामि चलति। क्रान्तदर्शिन् इत्युक्ते किं, तस्य समाधानम् अत्र अहं करोमि, किन्तु विभक्तिं भवन्तः जानन्ति, प्रातिपदिकं स्मरन्ति, अतः नूतनं किञ्चित् प्रयत्नं कुर्वन्तु। कवयः कीदृशः शब्दः, किमन्तः शब्दः? ह्रस्व इकारान्त पुल्लिङ्ग शब्दः। कवि, कविः, कवी, कवयः। एतत् सर्वेषां स्पष्टं खलु? सुन्दरं। क्रान्तदर्शिनः, क्रान्तदर्शिन्, विद्यार्थी, विद्यार्थिनौ, विद्यार्थिनः, क्रान्तदर्शी, क्रान्तदर्शिनौ, क्रान्तदर्शिनः। अब क्रान्तदर्शी क्या होता है इति अर्थं वयम् अग्रे पश्यामः, चिन्ता नास्ति। किन्तु विभक्ति ज्ञानम्, अन्त ज्ञानं, प्रातिपदिक ज्ञानम् एतत् भवन्तः कर्तुं शक्नुवन्ति। अतः एवं पाठे अपि बहवः शब्दाः आगच्छन्ति, तान् पश्यन्तु। एकवारं पठन्ति तर्हि किञ्चित् स्पष्टं भवति। द्विः बद्धं सुबद्धं भवति। बन्धनं कुर्मः, एकवारं बन्धनं कुर्मः, रज्जु उद्घाटनं भवति, दाम उद्घाटनं भवति। किन्तु ग्रन्थिद्वयं कुर्मः बन्धनं, तर्हि उद्घाटनं कठिनं भवति। अतः न्यूनातिन्यूनं द्विवारम् उच्चारणं कृत्वा पाठं पठामः। पठिष्यन्ति सर्वे, आम् अथवा न? एतत् अभ्यासं लिखन्तु, पठन्तु। श्वः आगामी वर्गे वयं पठामः। तावत् पर्यन्तं शान्तिमन्त्रेण वयं वर्गस्य सम्पन्नतां कुर्मः। सम्यक् उपविशामः, नेत्रे निमील्य प्रथमवारं प्रथमं श्लोकार्धम् अहं वदामि, अनन्तरं सर्वे मिलित्वा वदामः। ॐ सर्वे भवन्तु सुखिनः, मिलित्वा ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः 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 शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। सर्वेभ्यो नमः। नमो नमः सर, धन्यवादः। शुभ रात्रि। नमो नमः। धन्यवादः महोदय। स्वागतम्। पुनर्मिलामः। नमो नमः। धन्यवादः।